विष्णुदत्तकृत विष्णुदत्तकृतश्रीदत्तात्रेयस्तोत्रं दत्तात्रेयम् हरिं कृष्णम् उन्मादं प्रणतोऽस्यहम् आनन्ददायकं देवं मुनिबालं दिगम्बरं पिशाचरूपिणं विष्णुं वन्देऽहं ज्ञानसागरं योगिनं भोगिनं नग्नम् अनसूयात्मजं कविं भोगमोक्षप्रदं वन्दे सर्वदेवस्वरूपिणम् उरुक्रमं विशालाक्षं परमानन्दविग्रहं वरदं देवदेवेशं कार्त्यवीर्यवरप्रदं नानारूपधरं हृद्यं भक्तचिन्तामणिं गुरुं विश्ववन्द्यपदां भोजं योगिहृत्पद्मवासिनं प्रणतार्तिहरं गूढं कुत्सिताचारचेष्टितं मिताचारं मिताहारं भक्षा प्रमाणं प्राणनिलयं सर्वाधारं न तोऽस्यहं सिद्धसाधकसंसेव्यं कपिलं कृष्णपिङ्गलम् विप्रवर्यं वेदविदं वेदवेद्यस्तमं पराशक्तिपदाश्लिष्टं राजराज्यप्रदं राज, शिवं शुभदं सुन्दरग्रीवं सुशीलं शान्तविग्रहं योगिनं रामयास्पृष्टम् रामा मं रमाप्रियं प्रणतोऽस्मि महादेवं शरणं भक्तवत्सलं वीरं वरेण्यं वृषभं वृषाचारं वृषप्रियम् अलिप्तमनघं मेध्यम् अनादिमगुणं परम् अनेकमेकमीषाणाम् अनन्तमणिकेतनम् अध्यक्षमसुरारातिं शमं शान्तं सनातनम् गुह्यं गम्भीरं गहनं गुणज्ञं गह्वरप्रियं श्रीदं श्रीशं श्रीनिवासं श्रीवत्साङ्कं परायणम् जपन्तं जपतां वन्द्यं जयन्तं विजयप्रदम् जीवनं जगतः सेतुं जनानां जातवेदसं यज्ञमिज्ञं यज्ञभुजं यज्ञेशं यजुः यष्टारं फलदं वन्दे साष्टाङ्गं परयामुदा ఇతి విష్ను దత్తకృత శ్రి దత్తా త్రేయా స్తో